कृष्णौ बलज्ञानकार्यौ कृष्णारमणराज्यतौ पुष्णीता मम सद्बुद्धिं वृष्णिवासिष्ठवंशजौ एकं च तत्त्वतो ज्ञातुं विना सर्वज्ञतां नरः न समर्थो महेन्द्रोऽपि तस्मात् सर्वत्र जिज्ञसे। श्री गुरुभ्यो नमः। हरि ओम्। अभिवादे। मम नाम सुश्रुतः। एषा वाक् प्रसिद्धा वर्तते भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। एतदनुसारेण लौकिकाध्ययनेन सार्धं भारतस्य प्रतिष्ठाभूतयोः संस्कृति संस्कृतयोः पाठः विशेषेण पूर्णप्रगतिशालायां क्रियते इति ज्ञात्वा तत्रैव सप्तवर्षाणि अपठम्। तदनन्तरं लौकिकाध्ययनेन साकं शास्त्राध्ययनमपि कर्तव्यम् इति विशेष अध्ययनलिप्सया पूर्णप्रगतिशालायाः अविभाज्य अङ्गभूते प्रकृतिदेव्या लालिते विशेषतः श्री विश्वेशतीर्थ श्रीपादानाम् अनुग्रह विषयीभूते आनन्ददायके आनन्दवने इदानीं पठन्नस्मि। अधुना एव दशमकक्षीय परीक्षा समाप्ता। एतस्याः पूर्वसिद्धता आनन्दवने एव कृता। आनन्दवनस्य अध्ययनपद्धतिः विलक्षणा वर्तते। एषा वाक् सुप्रसिद्धा। स्वाध्यायप्रवचने एवेति नाको मौद्गल्यः इति। तदनुसारेण स्वाध्यायः अत्रत्यः ध्येयः। स्वाध्यायेन अध्ययने काचन स्वतन्त्रता लभ्यते। अनया अध्ययने वेगः नैरन्तर्यञ्च वर्धते। अनेन क्रमेण अहं प्रायः अर्धवर्षाभ्यन्तरे एव दशमकक्षीयपठ्यविषयं समाप्तुं समर्थः अभवम्। अवशिष्टे काले ओलम्पियाड्स् केवीपीवै इत्यादि परीक्षासिद्धतां कुर्वन्नासम्। अनेन पठ्यविषये दार्ढ्यं वर्धते स्म। अध्ययनेन सह अध्यापनमपि कर्तुं विशेषः अवकाशः अत्र लब्धः। अत्र आनन्दवने इयान् विशेषः अस्ति। अस्माकम् अध्ययनं न केवलं प्रकोष्ठसीमितमस्ति, किन्तु वयं बहुवारं तत्र गोशालाया गोषु मध्ये उपविश्य अथवा उत्तुङ्गशिलासु उपविश्य वा अपठाम इत्येतत् स्मरामि। अध्ययने साहाय्यं कर्तुम् अनेके शिक्षकाः प्रत्यक्षतः परोक्षतश्च पाठितवन्तस्सन्ति। न केवलं शाला अध्यापकाः, किन्तु अनेके साधकाः अस्मासु प्रीतिमन्तस्सन्तः अस्मान् अपाठयन्। दशमकक्षापरीक्षायाम् अस्माकम् उन्नतये कारणीभूताः शिक्षकाः, शिक्षक्यः, आचार्याः, सहपाठिनश्च ये सन्ति तान् सर्वानपि नमस्कृत्य विरमामि। श्रीकृष्णार्पणमस्तु।